चतुर्थोऽध्यायः। हरिः ॐ बिभ्राड्बृहत् पिबतु सोम्यं मध्वायुर्दधग्नपताववृणोतं वातजूतो यो अभिरक्षतितमना प्रजाः पुपोखपुरुदा विराजते। उदुत्यञ्जातवेदसन्देवं वहन्ति केतवः रशे विश्वाय सूर्यम् जेना पावकचक्षसा भुरण्यन्तं जनाम् अनु त्वं वरुण पश्यसि। दैव्यावद्वर्जो आगतगौरथेन सूर्यत्वचा जग्नगौ समञ्जाते तं प्रज्ञतायं वेणस्य तरान् देवानां तं प्रज्ञथा पूर्वथा विश्वथे मथा ज्येष्ठतातिं बर्हि खदगुं स्वर्विदं प्रतीचेदं रजनान् दोहसे दुरिमाशुञ्जयन्तमनुया सुवर्धसे। अयं वेनश्चोदयत्प्रश्निगर्भा ज्योतिर्जरायुरजसो विमाने इममपाग्सङ्गमे सूर्यस्य शिशोन्न विपरामतिभिरिहन्ति। चित्रं देवानामुदगादनीकं चक्षुरमित्रस्य वरुणस्याग्नेः आप्राद्या वा पृथिवी अन्तरिक्षगो सूर्य आत्मा जगतस्तु कश्च आन इडाभिर्वेदथे सुषष्टि विश्वानरः सविता देव एतो अपि यथा जुवानो मत्सथानो विश्वान् जगदभिवितवे मनीखा यदध्यकच्रवृत्रहन्नुदगा अभिसूर्ज सर्वान्तादेन्द्र वशे तरणिर्विश्वदर्शतो ज्योतिर्क्रदशि सूर्ज विश्ववाभासिरोचनं तत्सूर्यस्य देवत्वं तन्महित्वं मद्याकर्तो विततग्गुं सञ्झभार जदेदयुक्तहरितः सदस्थादाद्रात्रीवासस्तनुते शिवस्मै तन्मित्रस्य वरुणस्याभिचक्षे सूर्यो रूपं कृणुते द्यौरूपस्थे अनन्तमन्यदृश्यस्य पाजः कृष्णमन्यदरितः सम्भरन्ति। बर्महामसि सूर्यबडादित्यवहाम् असि महस्ते सतो महिमा परस्यते धा देव महासि बट्सूर्यस्रवसावहाम् असि सत्रादेव महाम् असि देवानाम सूर्या पुरोहितो विभुज्योतिरदाभ्यम् श्रायन्त इव सूर्यं विश्वेन्द्रस्य भक्षता वसूनि जाते जनमान ओजसा प्रतिभागन्नदीधिमा अद्या देवा उदिता सूर्यस्य निरग्गोहसः पिपृता निर्वद्यात तन्नो मित्रो वरुणो मामहन्तामदितिः सिन्धुः पृथिवी उदद्योः आकृष्णेन रजसा वर्तमानो निवेशयन्नमृतं मर्त्यं च हिरण्ययेन सविता रथेन देवो जाति भुवनानि पश्यन्। ॐ तत्सत्।